परिजात्री सप्तसर्गपिता देवाय तन्वानां पुरुषं कसुं यज्ञेन यज्ञमादन्त देवास्तानि धर्माणि प्रथमानि आसन्नतेन महिमान सचन्त यत्र पूर्वे साध्या सन्ति दिवा। नारायणाय स्वाहा। सहस्र शीर्षा पुरुष सहस्राक्ष सहस्र पाद स भूमि विश्वतो ऋत्वा तदेकसाङ्कुलं पुरुषे वेदं सर्वं यत् भूतं यत् भव्यम् उताभूतं प्रतिष्ठानो यतन्नेनातिरोति एतावानस्य महिमानो जायत पुरुषपादो विश्वा भूतानि त्रिपादश्यां तन्निवि त्रिपादूर्ध्वौ पुरुषपादो ओम सहस्र शीर्षा पुरुष सहस्राक्ष सहस्र पाद स भूमि विश्वतो ऋत्वा तदेकसाङ्कुलं पुरुषे वेदं सर्वं यत् भूतं यच्च भव्यम् उतामृतत्वशेषानो यदन्नेनातिरोति एतावानस्य महिमातो जायत पुरुषपादो विश्वा भूतानि त्रिपादस्यावृतं त्रिपादो ऊर्ध्वा उदय पुरुषपादो श्रिया पुनः ततो विश्वचक्राम शासनान तस्मात् विराट जात विराटो अधिपुरुषो।